नारायणीयं दशकं 53 धेनुकासुरवतम् सर्वत्र गोविंदनाम संगीर्तनम् गोविंदा गोविंदा अतीत्यानपि जम्बुकत्वे नोपाकदानग्रज संयुतस्त्वं जम्बूफलानीव तदा निरास्तः तालेषु खेलन् भगवन् निरास्तः विनिघ्नति त्वय्यथ जम्बुकौगं सनामकत्वाद् वरुणस्तदानीं भयाकुलो जम्बुगनामधेयं श्रुति प्रसिद्धं व्यथितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वं सत्यं फलं जातमिहेतिहासी बालैः समं तालफलान्यभुङ्क्ताः मधुत्रवशृन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्वा तृप्तैश्च तृप्तैर्भवनं फलौघं वहद्भिराखा खलु पालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान्यतद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाकिरोगात् सर्वत्र गोविंदनाम संगीर्तनं गोविंदा गोविंदा।